श्रीभूवराह अष्टोत्तरशतनामस्तोत्रम्। ध्यानम् श्वेतं सुदर्शनधराङ्किता बाहुयुग्मम् दंष्ट्राकरालवदनं धरया समेतम् ब्रह्मादिभिः सुरगणैः परिसेव्यमानम् ध्यायेद्वराहवपुषं निगमैकवेद्यम्। स्तोत्रम् श्रीवराहो महीनाथः पूर्णानन्दो जगत्पतिः निर्गुणो निष्कलो अनन्तो दण्डकान्तकृदव्ययः हिरण्याक्षान्तकृद्देवः पूर्णाषाढुण्यविग्रहः लयोदधि विहारी च सर्वप्राणिहिते रतः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः वेदान्तवेद्यो वेदी च वेदगर्भः सनातनः सहस्राक्षः पुण्यगन्धः कल्पकृत्क्षितिभृद्धरिः पद्मनाभः सुराध्यक्षो हेमाङ्गो दक्षिणामुखः महाकोलो महाबाहुः सर्वदेव नमस्कृतः हृषीकेशः प्रसन्नात्मा सर्वभक्तभयापहः यज्ञभृद्यज्ञकृत्साक्षी यज्ञाङ्गो यज्ञवाहनः हव्यभुक् हव्यदेवश्च सदा व्यक्तः कृपाकरः देवभूमि गुरुः कान्तो धर्मगुह्यो वृषाकपिः स्रवत्तुण्डो वक्रदंष्ट्रो नीलकेशो महाबलः पूतात्मा वेदनेता च वेदहर्तृशिरोहरः वेदान्तविद्वेदगुह्यः सर्ववेदप्रवर्तकः गभीराक्षस्त्रीधामा च गभीरात्मामरेश्वरः आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः सिन्धुतीरनिवासी च क्षेमकृत्सात्वतां पतिः इन्द्रत्राता जगत्त्राता चेन्द्रदोर्दण्डगर्वः भक्तवश्यो सदोद्युक्तो निजानन्दो रमापतिः श्रुतिप्रियः शुभाङ्गश्च पुण्यश्रवणकीर्तनः सत्यकृत् सत्यसङ्कल्पः सत्यवाक् सत्यविक्रमः सत्ये निगूढः सत्यात्मा कालातीतो गुणाधिकः परञ्ज्योतिः परन्धाम परमः पुरुषः परः कल्याणकृत् कविः कर्ता कर्मसाक्षी जितेन्द्रियः कर्मकृत् कर्मकाण्डस्य सम्प्रदाय प्रवर्तकः सर्वान्तकः सर्वगश्च सर्वदः सर्वभक्षकः सर्वलोकापतिः श्रीमान् श्रीमुष्णेशः शुभेक्षणः सर्वदेव प्रियः साक्षीत् एतन्नामाष्टकं शतम् सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः सततं प्रातरुत्थाय सम्यगाचम्यवारिणा जितासनो जितक्रोधः पश्चान्मन्त्रमुदीरयेत् ब्राह्मणो ब्रह्मविद्यायां चाक्षत्रियो राज्यमाप्नुयात् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमावाप्नुयात् सकामो लभते कामान् निष्कामो मोक्षवाप्नुयात् इति श्रीवराह पुराणे धरणीवराह संवादे श्रीभूवराह अष्टोत्तरस्तवः।